भगवत गीता पारायणम गीता विषय भाषणम इति भिन्न भिन्न स्थानेषु कृतवन्तः। तत्र भगवत गीतायाः मुख्यत्वं बोधितवन्तः। भगवत गीता अस्माकं जीवने कीदृशं मार्गदर्शनं करोति, भगवत गीतातः कथं जनाः प्रचोदनं प्राप्नुवन्ति इति सर्वं सम्यक् भाषणं कृतवन्तः। जनाः अपि बहु प्रचोदिताः। तदनन्तरं सप्ताहद्वयानन्तरं वयं स्वामिनः विवेकानन्दस्य जन्मदिनम् आचरितवन्तः। तदा विवेकानन्दस्य विषये जीवनविषये अपि सर्वत्र उक्तवन्तः, सर्वे प्रचोदनं प्राप्नुवन्तु तस्य जीवनतः, तादृशाः महापुरुषाः भारते जीवितवन्तः इति। जगन्मातुः चरणारविन्दे मदीय नमस्कारान् समर्पयामि। द्वयोः रामयोः मध्ये मध्यस्थः रामः अत्र अस्ति। एकत्र जय रामः, अन्यत्र रघुरामः। अहं रामः। एतस्मिन् उत्तमदिने उत्तमः विषयः चिन्तितः। अस्माकं देशस्य विकासः अपेक्षितः अस्ति। अस्माकं माता भारतमाता सर्वराज्यानां मार्गदर्शनार्थं भवेत्। अस्माकं माता भारतमाता शक्तियुक्ता बुद्धियुक्ता अस्ति। तस्याः मार्गदर्शनेन सम्पूर्णविश्वस्य विकासः भवेत् इति अस्माकं पूर्वजानां सङ्कल्पः। स एव सङ्कल्पः इदानीं चिन्तितः अस्ति। विचारदृष्ट्या अत्र विषयः प्रदत्तः अस्ति। आरम्भसमये परिचयसमये एकः उक्तवान्, केचन वदन्ति मृता भाषा इति, तेन जानन्ति अमृता भाषा एषा इति। अन्य एकम् उक्तवान् डेड् लाङ्ग्वेज् इति। संस्कृतभारत्याः कार्य आरम्भ अनन्तरं सर्वे वदन्ति संस्कृतं डेड् ईज़ी लाङ्ग्वेज् इति। अतः अधिकाः जनाः, सामान्याः जनाः, ग्रामेषु ये वासं कुर्वन्ति ग्रामीणाः जनाः संस्कृत उन्मुखाः सन्ति संस्कृतभारत्याः कार्यकर्तॄणां प्रयत्नेन। अस्माकं कार्यकर्तारः निरन्तरं एतन्निमित्तं प्रयत्नं कुर्वन्ति। तेषां निमित्तम् एतस्मिन् अवसरे सर्वेषां कार्यकर्तॄणां कृते मम अभिनन्दनानि निवेदयामि। पट्टिमन्त्रम् इति विशिष्य तमिळ्नाडुराज्ये बहु विख्यातः कार्यक्रमः एव। तत्र वाक्चातुर्यं प्रकटयन्ति भाषणकर्तारः। एवं यथा तमिळ्भाषया भाषणं कर्तुं समर्थाः सन्ति, एवमेव संस्कृतभाषया अपि सरलतया निरर्गलतया भाषणं कर्तुं समर्थाः अत्र उपस्थिताः सन्ति। स्वस्वविचारान् अत्र उक्त्वा सर्वान् आनन्दयितुम् अत्र उपस्थिताः सन्ति संस्कृतकार्यकर्तारः। वादविषयः, वादविवादः संस्कृतवाङ्मये नूतनः न, अपूर्वः न। वेदकालात् आरभ्य इतिहासेषु, पुराणेषु, काव्येषु सर्वत्र वयं द्रष्टुं शक्नुमः। रघुवंशे अपि दिलीपसिंह द्वयोर्मध्ये वादः बहु प्रसिद्धः अस्ति। एवम् एषः विषयः, वादविषयः नूतनः न संस्कृतजगति। किन्तु
एतस्मिन् कालकण्ठे संस्कृतेन एतादृशवाद विवादः साध्यः वागिदि यदा प्रश्नः भवति अत्र अस्ति निरूपणं साध्यमेव सुसाध्यमेव तदर्थमेव एषः वादमण्डपः आयोजितः अस्ति। विषयः तु सरलः विषयः एव किन्तु गभीरः विषयः अपि अस्ति। समाजकार्यप्रचोदनाय अत्यन्तम् आवश्यकं किमस्ति, कथं वयं प्रचोदनं प्राप्नुमः इति एकं चिन्तनम् आगच्छति। तदपि समाजकार्यं किमर्थं? स्वलाभाय न, राष्ट्रनिर्माणाय, राष्ट्रकल्याणाय, विश्वकल्याणाय वयं समाजकार्यं कर्तुम् इच्छामः।